प्रातः स्मरामि हृदि संस्फुरद् आत्मतत्त्वं सच्चित् सुखं परमहंसगतिं तुरीयं यत्स्वप्नजागरसुषुप्तम् अवैति नित्यं तद्ब्रह्म निष्कलम् अहं न च भूतसङ्घः प्रातर्भजामि मनसां वचसाम् अगम्यं वाचो विभान्ति निखिला यदनुग्रहेण यद्नेति नेति वचनैर्निगमा अवोचुः तं देवदेवम् अजम् अच्युतम् आहुरग्र्यम् प्रातर्नमामि तमसः परम् अर्कवर्णं पूर्णं सनातनपदं पुरुषोत्तम आख्यं यस्मिन् इदं जगत् अशेषम् अशेषमूर्तौ रज्ज्वां भुजङ्गम इव प्रतिभासितं वै श्लोकत्रयम् इदं पुण्यं लोकत्रयविभूषणं प्रातःकाले पठेद्यस्तु स गच्छेत् परमं पदम् इति श्रीशङ्कराचार्य प्रातःस्मरणस्तोत्रम्। प्रातः स्मरामि गणनाथम् अनाथबन्धुं सिन्धूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यं प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलम् अखिलं च वरं ददानं तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजामि अभयदं खलु भक्तशोकदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशन हव्यवाहम् उत्साहवर्धनम् अहं सुतमीश्वरस्य श्लोकत्रयम् इदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् इति श्रीगणेशप्रातःस्मरणस्तोत्रम्। प्रातः स्मरामि भवभीतिमहार्तिशान्त्यै नारायणं गरुडवाहनम् अब्जनाभं ग्राहाभिभूतवरहारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रं प्रातर्नमामि मनसा वचसा च मूर्ध्ना पादारविन्दयुगलं परमस्य पुंसः नारायणस्य नरकार्णवतारणस्य पारायणप्रवणविप्रपरायणस्य प्रातर्भजामि भजताम् अभयङ्करं तं प्राक् सर्वजन्मकृतपापभयापहत्यै यो ग्राहवक्त्रपतिताङ्घ्रिगजेन्द्रघोरशोक प्रणाशनकरो धृतशङ्खचक्रः श्लोकत्रयम् इदं पुण्यं प्रातः प्रातः पठेत्तु यः लोकत्रयगुरुः तस्मै दद्याद् आत्मपदं हरिः इति श्रीमहाविष्णुप्रातःस्मरणस्तोत्रम्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं रुचोऽथ तनूर्यजूंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकम् अलक्ष्यम् अचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिर्ब्रह्मेन्द्रपूर्वकसुरैर्नतम् अर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारम् अनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनम् आदिदेवं श्लोकत्रयम् इदं भानोः प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखम् अवाप्नुयात् इति श्रीसूर्यनारायण प्रातःस्मरणस्तोत्रम्।